श्रीगुरुभ्यो नमः। मूकपञ्चशती आर्यशतकं 39 to 42। 39 मधुकरसहचरचिकुरैः मदनागमसमयदीक्षितकटाक्षैः मण्डितकम्पातीरैः मङ्गलकन्दैर्ममास्तु सारूप्यम्। 40 वदनारविन्दवक्षो वामाङ्कतटीवशं वधीभूता पुरुषत्रितये त्रेधा पुरन्ध्रीरूपा त्वमेव कामाक्षी। 41 बाधाकरीं भवाब्धेः आधाराद्यं भुजेषु विचरन्तीं आधारीकृतकाञ्चीं बोधामृतवीचिमेव विमृशामः। कलयाम्यन्तः शशधर कलयाङ्कितमौलिम् अमलचिद्वलयाम् अलयाम् आगमपीठी निलयां वलयाङ्कसुन्दरीम् अम्बाम्। 39 and 40 are in ragam Hamsanadam. 41 to 50 will be in ragam Bahudhari. मधुकर सहचर चिकुरैः मदनागमसमयदीक्षितकटाक्षैः मण्डितकम्पातीरैः मङ्गलकन्धैर्ममास्तु सारूप्यम्। वदनारविन्दवक्षो वामाङ्कतटीवशं वधीभूता पुरुषत्रितये त्रेधा पुरन्ध्रीरूपा त्वमेव कामाक्षी। बाधाकरीं भवाब्धेः आधाराद्यं भुजेषु विचरन्तीम् आधारीकृतकाञ्चीं बोधामृतवीचिमेव विमृशामः। कलयाम्यन्तशशधर कलयाङ्कितमौलिम् अमलचिद्वलयाम् अलयाम् आगमपीठी निलयां वलयाङ्कसुन्दरीम् अम्बाम्।